महाशिव पुराण श्री कोटिरुद्र संहिता 35वां अध्याय। शिव सहस्र नाम स्तोत्र। ऋषियों ने पूछा, हे सूत जी, भगवान श्रीहरि विष्णु ने जिन सहस्र नाम स्तोत्रों द्वारा त्रिलोकीनाथ भगवान शिव को प्रसन्न किया था और जिसके प्रभाव स्वरूप उन्हें सुदर्शन चक्र प्रदान किया, उनका महात्म्य हमें सुनाइए। ऋषियों के प्रश्नों का उत्तर देते हुए सूत जी बोले, हे ऋषिगणों, त्रिलोकीनाथ कल्याणकारी भक्त वत्सल भगवान शिव को प्रसन्न करने वाले शिवजी के सहस्त्र नाम मैं आपको सुनाता हूँ। शिवः हरः मृडः रुद्रः पुष्करः पुष्पलोचनः अर्थिगमयः सदाचारः शर्वः शंभुः महेश्वरः चंद्रापीडः चंद्रमौली विश्वं विश्वंभरेश्वरः वेदांत सारसंदोहः कपाली नीललोहितः ध्यानाधारः अपरिच्छेद्यः गौरीभर्ता गणेश्वरः अष्टमूर्तिः विश्वमूर्तिः त्रिवर्ग स्वर्ग साधनः ज्ञानगमय दृढ़ प्रज्ञः देवदेवः त्रिलोचनः वामदेवः महादेवः पटुः परिवृढ़ः दृढ़ विश्वरूप विरूपाक्षः वागीशः शुचिसत्तमः सर्व प्रमाण संवादी विशांकः विश्वाहनः ईशः पिनाकी खटवांगी चित्रवेशः चिरंतनः तमोहरः महायोगी गोप्ता ब्रह्मा धूर्जटी कालकालः कृत्तिवासाः सुभगः प्रणवात्मकः उन्नघः पुरुषः जुष्यः दुर्वासाः पुरुषासनः दिव्यायुधः स्कंदगुरुः परमेष्टि परात्परः अनादिमध्यनिधनः गिरीशः गिरिजाधवः कुबेरबंधुः श्रीकंठः लोकवर्णोत्तमः मृदुः समाधिवेद्यः कोदंडी नीलकंठ परश्वधी विशालाक्षः मृगव्याधः सुरेशः सूर्यतापनः धर्मधाम क्षमाक्षेत्रम भगवान भगनेत्रभित उग्रः पशुपतिः तर्थ्यः प्रियभक्तः परन्तपः दाता दयाकरः दक्षः कपर्दी कामशासनः श्मशाननिलयः सूक्ष्मः श्मशानस्थ महेश्वरः लोककर्ता मृगपतिः महाकर्ता महौषधिः उत्तरः गोप्तियः गोप्ता ज्ञानगमयः पुरात्नः नीतियः सुनीतियः शुद्धात्मा सोमः सोमरथः सुखी सोमपः अमृतपः सौम्यः महातेजाः महाद्युतिः तेजोमयः अमृतमयः अन्नमयः सुधाप्तियः अजातशत्रुः आलोकः संभाव्यः हव्यवाहनः लोककरः वेदकरः सूत्रकारः सनातनः महर्षि पिलाचार्यः विश्वदीप्तियः त्रिलोचनः पिनाकपाणियः भूदेवः स्वस्तिदः स्वस्तिकृत सुधीः धात्रिधामा धामकरः सर्वगः सर्वगोचरः ब्रह्मसृक् विश्वसृक् सर्गः कर्णिकार प्रियः कवियः शाखः विशाखः गोशाखः शिवः भिष्गनुत्तमः गंगाप्लवोदकः भव्यः पुष्कलः स्थप्तियः स्थिरः विजितात्मा विधेयात्मा भूतवाहन सारथियः सगणः गणकायः सुकीर्तियः छिन्नसंशयः कामदेवः कामपालः भस्मोद्धूलित विग्रहः भस्मप्रियः भस्मशायी कामी कांतः कृतागमः समावर्तः अनिवृत्तात्मा धर्मपुंजः सदाशिवः अकल्मषः चतुर्बाहु दुरावासः दुरासदः दुर्लभः दुर्गमः दुर्गः सर्वायुध विशारदः अध्यात्मयोगनिलयः सुतंतु तंतुवर्धनः शुभांगः लोकसारंगः जगदीशः जनार्दनः भस्मशुद्धिकरः मेरुः ओजस्वी शुद्ध विग्रह असाध्यः साधुसाध्यः भृत्यमर्कटरूपधृक् हिरण्यरेताः पौराणः रिपुजीभरः बली महाहृदः महागर्तः सिद्धवृंदारवंदितः व्याघ्रचर्मांबरः व्याली महाभूतः महानिधियः अमृताशः अमृतवपुः पांचजन्य प्रभंजन पंचविंशति तत्वस्थः परिजातः परावरः सुलभः सुव्रतः शूरः ब्रह्मवेदनिधियः निधियः वर्णाश्रम गुरुः वर्णी शत्रुजित शत्रुतापनः आश्रमः क्षपणः क्षामः ज्ञानवान अचलेश्वरः प्रमाणभूतः दुर्जेयः सुपर्णः वायुवाहनः धनुर्धरः धनुर्वेदः गुणराशियः गुणाकरः सत्यः सत्यपरः अदीनः धर्मागः धर्मसाधनः अनंतदृष्टियः आनंदः दंडः दमयता दमः अभिवाद्यः महामायाः विश्वकर्म विशारदः वितरागः विनीतात्मा तपस्वी भूत भावनः उन्मत्तवेषः प्रच्छन्नः जितकामः अजितप्रियः कल्याण प्रकृतियः कल्पः सर्वलोक प्रजाप्तियः तरस्वी तारकः मंदीन प्रधानः प्रभुः अव्ययः लोकपालः अंतर्हितात्मा कल्पादियः कमलेक्षणः वेदशास्त्रार्थ तत्वज्ञः अनियमः नियताश्रयः चंद्रः सूर्यः शनियः केतुः वरांगः विद्रुमच्छवियः भक्तिवश्यः परब्रह्म मृगबाणार्पण अनघः अद्रियः अदरालयः
कांतः परमात्मा जगद्गुरुः सर्वकर्मालयः तुष्टः मंगल्यः मंगलावृतः महात्पाः दीर्घत्पाः स्थविष्ठः स्थविरो ध्रुवः अह संवत्सरः व्याप्तिः प्रमाणं परमतपः संवत्सरकरः मंत्र प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः महारेताः महाबलः योगी योग्यः महातेजाः सिद्धिः सर्वादि अग्रह वसुः वसुम्नाः सत्यः सर्वपापहरोहरः सुकीर्तिशोभनः श्रीमान् वेदांग वेदविन्मुनियः भ्राजिष्णुः भोजन्मः भोक्ता लोकनाथ दुराधरः अमृतः शाश्वतः शान्तः बाणहस्तः प्रतापवान कमंडलुधरः धन्वी अवागमन सगोचरः अतीन्द्रियो महामायाः सर्वावासः चतुष्पथः कायोगी महानादः महोत्साहो महाबलः महाबुद्धिः महावीर्यः भूतचारी पुरंदरः निशाचरः प्रेतचारी महाशक्तिर्महाद्युतियः अनिर्देश्यवपुः श्रीमान् सवाचार्यं नोक्तियः बहुश्रुतः अमहामायाः नियतात्मा ध्रुवो ध्रुवः ओजस्तेजोद्युतिधरः जनकः सर्वशासनः नृत्यप्रियः नित्यनृत्यः प्रकाशात्मा प्रकाशकः स्पष्टाक्षरः बुधः मंत्रः समानः सारसंप्लवः युगादिकृत युगावर्त गंभीरः वृषवाहनः इष्टः अविशिष्टः शिष्टेष्टः सुलभः सारशोधनः तीर्थरूपः तीर्थनामा तीर्थदृश्यः तीर्थधः अपानिधियः अधिष्ठानम् दुर्जयः जयकाल्वितः प्रतिष्ठितः प्रमाणज्ञः हिरण्यकवचः हर्यः विमोचनः सुरगणः विद्येशः बिन्दुसंश्रयः बालरूपः अबलोन्मत्तः अविकर्ता गहनः गुहा कर्णम् कारणम् कर्ता सर्वबंध विमोचनः व्यवसायः व्यवस्थानः स्थानदः जगदादिजः गुरुदः ललितः अभेदः भावात्मात्मनि संस्थितः वीरेश्वर वीरभद्रः वीरासनविध्यः विराट वीरचूडामणिः वेत्ता चिदानंद नदीधरः आज्ञाधारः त्रिशूली शिपिविष्टः शिवालयः वाल्खिल्य महाचापः तिग्मांशुः बधिरः खगः अभिरामः सुशर्णः सुब्रह्मण्यः सुधाप्तियः मघवान कौशिकः गोमान विरामः सर्वसाधनः ललाटाक्षः विश्वदेह सारः संसार चक्रभूत अमोघदंडः मध्यः हिरण्यः ब्रह्मवर्चसी परमार्थः परोमायी शंबरः व्याघ्रलोचनः रुचियः विर्च्यः स्वरबंधु वाचस्पति अहर्प्तियः रवियः विरोचनः स्कंदः शास्ता वैवस्वतो यमः युक्तिरुन्नतकीर्तियः सानुरागः पनर्जयः कैलासाधिपतियः कांतः सविता रविलोचनः विद्वत्तमः वीतभयः विश्वभर्ता अनिवारितः नित्यः नियत कल्याणः पुण्यश्रवण कीर्तनः दूरश्रवाः विश्वसः ध्येयः दुःस्वप्ननाशनः उत्तारणः दुष्कृतिः विज्ञेयः दुस्सह अभवः अनादियः भूर्भुवो लक्ष्मीः किरीटी त्रिदशाधिपः विश्वगोप्ता विश्वकर्ता सुवीरः रुचिरागंध जननः जनजन्मादियः प्रीतिमान नीतिमान घुवः वसिष्ठः कश्यपः भानुः भीमः भीम पराक्रमः प्रणवः सत्पथाचारः महाकोशः महाधनः जन्माधिपः महादेवः सकलागम्पारगः तत्वम् तत्ववित् एकात्मा विभुः विश्वभूषणः ऋषियः ब्राह्मणः ऐश्वर्य जन्म मृत्युजरातिघः पंचयज्ञस्मुत्पत्तिः विश्वेशः विमलोदयः आत्मयोनियः अनाद्यन्तः वत्सलः भक्तलोकधृक् गायत्री वल्लभः प्रांशु विश्वावासः प्रभाकरः शिशुः गिरिरः सम्राट सुषेणः सुरशत्रुः अमोघृष्टनेमियः कुमुदः विगतज्वरः स्वयं ज्योतिस्तनु ज्योतिः आत्मज्योतिः अचंचल पिंगलः कपिलश्मश्रुवः भालनेत्र त्रयीत्नुः ज्ञानस्कंदो महानीतियः विश्वोत्पत्तियः उपलवः भगो विवस्वानादित्यः योगपारः दिवसपतियः कल्याण गुणनामा पापः पुण्यदर्शनः उदारकीर्तियः उद्योगी सद्योगी सत्सन्मयः नक्षत्रमाली नाकेशः स्वाधिष्ठान पदाश्रयः पवित्र पापहारी मणिपूरः नभोक्तियः हृत्पुंडरीक मसीनः शक्रः शान्तः वृषाक्तियः उष्णः गृहपतियः कृष्णः समर्थ अनर्थनाशनः अधर्मशत्रुः अज्ञेयः पुरुहूतः पुरुश्रुतः ब्रह्मगर्भः बृहद्गर्भः धर्मधेनुः धनागमः जगद्धितैषी सुगतः कुमारः कुशलागमः हिरण्यवर्णा ज्योतिष्मान नानाभूतर्तः ध्वनियः अरागः नयनाध्यक्षः विश्वामित्रः धनेश्वरः ब्रह्मज्योतिः वसुधामा महाज्योतिर्नुत्तमः मातामहः मातृश्वा नभस्वान् नाघारधृक् पुलस्त्यः पुलः अगस्त्यः जातुकर्ण्यः पराशरः निरावरण निर्वारः वैरण्च्यः विष्टश्रवाः आत्मभूः अनिरुद्धः अत्रियः ज्ञानमूर्तियः महायशाः लोकवीराग्रणीयः वीरः चण्डः सत्यपराक्रमः व्यालाकल्पः महाकल्पः
कल्पवृक्षः कलाधरः अनिलकृष्णुः अचलः रुचिष्णुः विक्रमोन्नतः आयुः शब्दप्तियः वेगी प्लवनः शिखिसारथ्यः असंसृष्टः अतिथ्यः शक्रप्रमाथी पादपासनः वसुश्रवाः हव्यवाः प्रतप्तः विश्वभोजनः जप्यः जरादिष्मनः लोहितात्मा तनुन्पात बृहद्श्व नभोयोनियः सुप्रतीकः तमिस्रः निदाघस्तपनः मेघः स्वक्षः परपुरञ्जय सुखानिलः सुलिष्पन्न सुरभियः शिशिरात्मकः वसंतो माधवः ग्रीष्मः नभस्यः बीजवाहनः अंगिरा गुरुः आत्रेयः विमलः विश्ववाहनः पावनः सुमतिर्विद्वानः त्रैविद्यः वरवाहनः मनोभ्रंशंकारः क्षेत्रज्ञः क्षेत्रपालकः जमदग्नियः बलनिधियः विगालः विश्वगालवः अघोरः अनुत्तरः यज्ञः श्रेष्ठः निःश्रेयसप्रदः शैलः गगनकुंदाभः दानवार्यः अरिंदमः रजनीजन कश्चारुः निःशल्यः लोकशल्यधृक् चतुर्वेदः चतुर्भावः चतुरश्चतुर्प्रियः आम्नेयः समाम्नेयः तीर्थदेव शिवालयः बहुरूपः महारूपः सर्वरूपश्चराचरः न्यायनिर्मायको न्यायी न्यायगमयः निरंजन सहस्रमूर्धा दुबेह सर्वशस्त्र प्रभंजन मुंडः विरूपः विक्रांतः दंडी दान्तः गुणोत्तमः पिंगलाक्षः जनाध्यक्षः नीलग्रीवः निरामयः सहस्रबाहु सर्वेशः शरण्यः सर्वलोकधृक् पद्मासनः परंज्योतिः पारंपर्यफलप्रदः पद्मगर्भः महागर्भः विश्वगर्भः विचक्षणः परावरज्ञः वरदः वरेण्यः महास्वनः देवासुरगुरुर्देवः देवासुरन्मस्कृतः देवासुरमहामित्रः देवासुरमहेश्वरः देवासुरेश्वरः दिव्यः देवासुरमहाश्रयः देवदेवमयः अचिन्त्यः देवदेवात्मसंयोगः सद्योनियः असुरव्याघ्रः देवसिंहः दिवाकरः विबुधाग्रचरश्रेष्ठः सर्वदेवोत्तमोत्तमः शिवज्ञानरतः श्रीमान् शिखिश्रीपर्वतप्रियः वज्रहस्तः सिद्धखड्गः नरसिंह निपाटनः ब्रह्मचारी लोकचारी धर्मचारी धनाधिपः नंदी नंदीश्वरः अनंतः नग्नव्रतधरः शुचियः लिंगाध्यक्षः सुराध्यक्षः योगाध्यक्षः युगावः स्वधर्म स्वर्गतः स्वर्गस्वरः स्वरमयस्वनः बाण अध्यक्षः बीजकर्ता धर्मवृद्ध धर्म संभावः दम्भः अलोभः अर्थविक्षंभोः सर्वभूत महेश्वरः श्मशाननिलयः त्र्यक्षः सेतुः अप्रतिमाकृतियः लोकोत्तर स्फुटालोकः त्र्यंबकः नागभूषणः अंधकार्यः मुखद्वेषी विष्णुकंधरपाटनः हीनदोषः अक्षय गुणः दक्षार्यः पूषदंतभित धूर्जटी खंड परशुः सकलो निष्कलः अनघः अकालः सकलाधारः पाण्डुराभः मृदो नटः पूर्णः पूर्यिता पुण्यः सुकुमारः सुलोचनः सामगेयप्रियः अक्रूरः पुण्यकीर्तियः अनामयः मनोजवः तीर्थकरः जटिलः जीवितेश्वरः जीवितंतकरः नित्यः वसुरेता वसुप्रदः सद्गतियः संस्कृतियः सिद्धियः सज्जातीयः खलकंटकः कलाधरः महाकालभूतः सत्यप्रायणः स्थानीयावण्यकर्ता लोकोत्तर सुखालयः चंद्रसंजीवन शास्ता लोकगूढ़ः महाधिपः लोकबंधुर्लोकनाथः कृतज्ञः कीर्तिभूषणः अनपायोक्षरः कांतः सर्वशस्त्रभृता वरः तेजोमायो द्युतिधरः लोकानामग्रणीयः अणुवः शुचिस्मितः प्रसन्नात्मा दुर्जयः दुर्तिक्रमः ज्योतिर्मयः जगन्नाथः निराकारः जलेश्वरः तुम्बवीणः महाकोपः विशोकः शोकनाशनः त्रिलोकपः त्रिलोकेशः सर्वशुद्धियः अधोक्षजः अव्यक्तलक्षणो देवः व्यक्ताव्यक्तः विशाम्पतियः वर्षीलः वरगुणः सारः मानधनः भयः ब्रह्मा विष्णु प्रजापालः हंसः हंसक्तियः वयः वेधा विधाता धाता सृष्टा हर्ता चतुर्मुखः कैलास शिखरावासी सर्वावासी सदाक्तियः हिरण्यगर्भः दुहिणः भूतपालः भूपतियः सद्योगी योगविद्योगी वरदः ब्राह्मण प्रियः देवप्रियो देवनाथः देवज्ञः देवचिंतकः विमाक्षः विशालाक्षः वृषदो वृषवर्धनः निर्ममः निर्हंकारः निर्मोहः निरुपद्रवः दर्पः दर्पदः दृप्तः सर्वर्तु परिवर्तकः सहस्रजित सहस्रार्ची स्निग्ध प्रकृति दक्षिणः भूत भव्य भवन्नाथः प्रभवः भूतिनाशनः अर्थः अनर्थः महाकोशः परकार्येक पंडितः निष्कंटकः कृतानंद निर्व्याजो व्याजमर्दनः सत्ववान सात्विक सत्यकीर्तियः स्नेहकृतागमः अकम्पितः गुणग्राही नैकात्मा नैकर्मकृत सुप्रीतः सुमुखः सूक्ष्मः सुकरः दक्षिणानिलः नंदिस्कंधधरः धुर्यः प्रकटः प्रीतिवर्धनः अपराजितः सर्वसत्वः गोविन्दः
सत्ववाहनः अधृततः स्वधृततः सिद्धः पूतमूर्तिः यशोधनः वाराह श्रृंधृक् श्रृंगी बलवान एकनायकः श्रुति प्रकाशः श्रुतिमान एक बंधु अनेककृत श्रीवत्सल शिवारंभः शांतभद्रः समः यशः भूषयः भूषणः भूतिः धृतकृत भूत भावनः अकंपः भक्तिकायः काल्हा नीलोहितः सत्यव्रतः महात्यागी नित्य शांतिरायणः परार्थवृत्तिर्वरदः विरक्तः विशारदः शुभदः शुभकर्ता शुभनामः शुभः स्वयं अनर्थितः अगुणः साक्षी अकर्ता कनकप्रभः स्वभावभद्रः मध्यः शत्रुघ्नः विघ्ननाशनः शिखंडी कवची शूली जटी मुंडी च कुंडली अमृत्युः सर्वद्रसिंहः तेजोराशिर्महाम्नियः असंख्येयो प्रमेयात्मा वीर्यवान वीर्यकोविदः वेद्य वियोगात्मा परावर मुनीश्वरः अनुत्तमो दुराधर्षः मधुर प्रियदर्शनः सुरेशः शरणं सर्वः शब्दब्रह्म सतांगतीयः कालपक्षः कालकालः कंकणीकृत वासुकीयः महेशवासः महीभर्ता निष्कलंक विशृंखलः द्युम्निस्तरणीयः धन्यः सिद्धिदः सिद्धिसाधनः विश्वतः संवृतः स्तुत्यः धोरस्कः महाभुजः सर्वयोनियः निरातंकः नरनारायण प्रियः निर्लेपो निष्प्रपंचात्मा निर्व्यग व्यंगनाशनः स्त्यव्यः स्वप्रियः स्तोता व्यासमूर्तियः निरंकुशः निर्वद्यम्योपायः विद्याराशियः रसप्रियः प्रशांत बुद्धि अक्षुण्णः संग्रही नित्य सुंदरः वैयाघ्रधुर्यः धात्रीशः शाकल्यः शर्वरीप्तियः परमार्थ गुरुर्दत्तः सूर्यः प्रतिभावत्सलः सोमः रसज्ञ रसदः सर्वसत्वावलंबनः। सूत जी बोले, हे मुनियों, इस प्रकार श्रीहरि विष्णु ने प्रतिदिन सहस्रनामों का पाठ करके भगवान शिव की स्तुति एवं पूजन कर उनके लिंग पर प्रत्येक नाम पर कमल का पुष्प चढ़ाया।